श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अतः पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमदशाखा अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अतश्चोर्ध्वं प्रस्तुतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न स सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तदपदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। त्वमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृद्धि प्रस्तुता पुराणी। निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्ति मूढा पदमव्ययं न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनस्रष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यश्चाप्युत्क्रामतीश्वरः। गृहीतैत्वानि संयाति वायुर्गन्धानि वाशयत् स्तोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भूज्ञानं वा गुणान्विता विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मानवस्थितं यतन्तो प्रकृतात्मानं नयनं पश्यन्त चेतसः। यथादित्यगतं तेजो जगद्भासयतेऽखिलं यश्चन्द्रमति यश्चज्ञो तत्तेजो विद्धि मामकं। गामाविश्य च भूतानि धारायां यहमोजसा पोष्णामि चोषधिः सर्वा सोमो भूतो रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्ता पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्णो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्देव दविदेव चाहं। द्वाविमो पुरुषो लोके क्षराक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमपुरुषस्वन्या परमात्मेयथा हृदा यो लोकत्रयमाविश्य विवर्तव्य ईश्वरा। यस्मात्तक्षरमतीतोऽहम् अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमा। यो मामेवमसम्मूढो जानाति पुरुषोत्तमा स सर्वविद् भजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रम् इदमुक्ता मया नघ
एतद्बुद्ध्वा बुद्धिमानस्य कृतकृतस्य भारत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगः समाप्तः।